प्रथमः स्वातन्त्र्यसङ्ग्रामः समग्रे देशे कोणे कोणे समग्रायाः क्रान्तेः अग्निः ज्वलन् आसीत्। झान्सी राज्ञी लक्ष्मीबाई नानासाहेबः च क्रान्तेः युवनायकौ आस्ताम्। आङ्ग्लसर्वकारः महाराजस्य मरणानन्तरं विना कारणं झान्सीराज्यं स्वायत्तीकर्तुं प्रयत्नम् अकरोत्, किन्तु महाराज्ञी तथा कर्तुम् अवकाशं न दत्तवती। युद्धं प्रवृत्तम्। राज्ञी ब्रिटिश् सेनां धैर्येण सम्मुखीकृतवती, किन्तु यदा दुर्गस्य रक्षणम् असाध्यम् इति ज्ञातं तदा सा दत्तकपुत्रं स्वपृष्ठे वस्त्रेण बद्ध्वा पुरुषवेषं धृत्वा अश्वम् आरुह्य रहस्यरूपेण दुर्गस्य मुखद्वारात् बहिः निर्गतवती। तदनन्तरं महाराज्ञा सह नन्दनः काशी चेति उभौ विश्वासपात्रभूतौ परिचारकौ आस्ताम्। ताभ्यां सह सा अग्रे गच्छन्ती आसीत्। पृष्ठतः शत्रूणां सेनायाः कश्चन भागः तस्याः अनुसरणम् अकरोत्। पुनः पुनः तया तैः सह युद्धं कुर्वत्या अग्रे गन्तव्यम् आसीत्। सर्वे अपि निरन्तरम् आदिनं विश्रान्तिं विना प्रयाणं कृत्वा सूर्योदयात् पूर्वं कालपीग्रामं प्राप्तवन्तः। कालपीग्रामे नानासाहेबस्य सहोदरः देशभक्तः श्री रावसाहेबः वासं करोति स्म। तस्य गृहस्य पुरतः रक्षकाः खड्गं गृहीत्वा रक्षणकार्ये निरताः आसन्। महाराज्ञी, अत्र भवती झान्सीराज्यस्य महाराज्ञी इति आश्चर्येण वदन्तः समीपम् आगत्य नमस्कारं कृतवन्तः रक्षकभटाः। रावसाहेबः अपि बहिः आगत्य महाराज्ञ्याः स्वागतं कृतवान्। लक्ष्मीबाई अश्वात् अवतीर्णा। रावसाहेबस्य परिवारस्य महिलाः तस्याः निद्रामग्नं पुत्रं स्वीकृत्य अन्तः गतवत्यः। पुरुषाः तस्याः अश्वशालां प्रति नेतुम् उद्युक्ताः, किन्तु अहो दुर्विधिः! कर्तव्यपालनं यत् कृतं तदर्थं महतीं तृप्तिम् अनुभवन् अश्वः श्रान्तिकारणतः अधः पतितवान्। अनुक्षणं तस्य प्राणाः निर्गताः। अधः पतितम् अश्वं दृष्ट्वा राज्ञी झटिति तस्य समीपम् आगत्य कण्ठेन तम् आलिङ्ग्य सान्त्वयितुम् उद्युक्ता। किन्तु मृतः अश्वः कथं वा उज्जीवितः भवेत्? राज्ञ्याः नेत्राभ्याम् अश्रुबिन्दवः पतिताः। अश्रूणि मोचयितुं विश्रान्त्यर्थं वा नास्ति राज्ञ्याः समयः। उषःकाले सा रावासाहेबेन सह उपविश्य अग्रिमरणनीतिं चर्चितवती। राज्ञ्याः गुप्तचराः आगत्य सूचितवन्तः, झान्सीपत्तने आङ्ग्लेयाः आदिनं लुण्ठनं मारणं च स्वेच्छया कुर्वन्तः। आङ्ग्लसेनायाः सूत्रधारः सर् ह्यूग्रोजः महासेनया सह इतः एव आगच्छन् अस्ति इति। राज्ञी रावसाहेबः क्रान्तिनायकः तात्याटोपे च द्वित्राणां सामन्तराजानां सेनाम् एकत्रीकृतवन्तः। तात्याटोपे नेतृत्वे सा सेना आगच्छन्तीम् आङ्ग्लसेनां सम्मुखीकर्तुं प्रस्थिता। कुन्दनामकस्य ग्रामस्य समीपे उभयोः अपि सेनयोः मेलनं जातम्। ततः घोरं युद्धं प्रवृत्तम्। सैन्यव्यवस्थां सम्यक् कर्तुम् अनुशासनं बोधयितुं वा तात्याटोपे वर्यस्य पर्याप्तसमयः न आसीत्। अतः अल्पे एव काले तस्य सैन्येन प्रतिगन्तव्यम् अभवत्। आङ्ग्लसेना कापलीं प्राविशत्, नगरं च सम्यक् अलुण्ठयत् च। दुर्गस्य अन्तः भुशुण्डिकाभिः स्फोटचूर्णैः च युक्तं शास्त्रागारम् आङ्ग्लानाम् अधीनम् अभवत्। तेन शत्रूणां शक्तिः प्रवृद्धा। आङ्ग्लसैनिकैः एतदर्थं विजयोत्सवः आचरितः। तथापि लक्ष्मीबाई रावसाहेबं
तात्याटोपे वर्यं वा बन्धुम् असमर्थानां तेषां महती निराशा अपि आसीत्। ते त्रयः वीराः सेनां पुनः मेलयित्वा ग्वालियरं प्राप्तवन्तः। ग्वालियरराजः सिन्धियः आङ्ग्लेयानां समर्थकः आसीत्। तद्देशीयाः सामान्याः जनाः तु क्रान्तिकारिणां पक्षं समर्थयन्तः आदरं प्रकटयन्ति स्म। यदा क्रान्तिकारिणः ग्वालियरं प्राप्तवन्तः तदा राजा सिन्धियः राजधानीं परित्यज्य पलायितवान्। राज्ञी परिवारजनाः च तान् आदरेण स्वागतीकृतवन्तः। ह्यूग्रोजः एतत् स्वस्य अपमानाय अमन्यत। सः जानाति स्म यत् सिन्धियः ग्वालियरसभाभ्यां यदि न प्रतिप्राप्नुयात् तर्हि ईस्ट् इण्डिया संस्थायाः रक्षकसामर्थ्ये अन्यराजाः अविश्वासन्तः भवन्ति इति। झान्सीराज्यम् इदानीम् आङ्ग्लानाम् अधीनम् आसीत् एव। अतः तत्र सेनायाः पूर्वभागस्य स्थापनस्य आवश्यकता न आसीत्। अतः हूग्रोजः झान्सीतः सैनिकान् आनाय्य महतीं सेनां सज्जीकृत्य ग्वालियरं लक्ष्यीकृत्य प्रस्थितवान्। एतत् प्रयाणं तस्य सौभाग्याय एव जातम्। ग्वालियरवासिनः क्रान्तिकारिणां विषये सहानुभूतिमन्तः आसन्। ते इच्छन्ति स्म यत् आङ्ग्लेयाः भारतं परित्यज्य गच्छेयुः इति। राजविषये अपि तेषां महती श्रद्धा आसीत् एव। राज्ञः मित्रपक्षेण आङ्ग्लेयसैन्येन सह युद्धं नाम राजविरोधः इति ते भावितवन्तः। अतः एतदवसरे ते तटस्थनीतिम् आश्रितवन्तः। ग्वालियर सैन्येन युद्धे सहभागः न स्वीकृतः। राज्ञी लक्ष्मीबाई धैर्येण एव सेनायाः अग्रभागे स्थित्वा युद्धं करोति स्म। विश्वासपात्रीभूतः तस्याः अश्वः दौर्भाग्यवशात् दिवङ्गतः आसीत् खलु। यं नूतनाश्वं सा आरूढवती आसीत् स च युद्धकलायाम् अनिपुणः युद्धगत्यादीनाम् अनभिज्ञः च। भूग्रोजः कश्चन समर्थः अनुभवी सेनापतिः। एतस्य नायकत्वे दलपतयः बहुषु युद्धेषु भागं गृहीतवन्तः आसन्। लक्ष्मीबाई पक्षस्य सैनिकाः समर्पितचित्ताः इति तु सत्यम् एव, किन्तु तेषु बहवः न प्रशिक्षिताः। अतः युद्धनिपुणानाम् आङ्ग्लसैनिकानाम् आक्रमणस्य सम्मुखीकरणे ते असमर्थाः जाताः। यदि ग्वालियर सैन्यं साहाय्यम् अकरिष्यत् तर्हि परिणामः अन्यः एव अभविष्यत् प्रायः। अपराह्नानन्तरं राज्ञी सेनाधिकारिणः उद्दिश्य प्रतिगच्छाम वयम्। पराजये निश्चिते वृथा प्राणत्यागः अविवेकस्य लक्षणम्। यदि प्राणाः रक्षिताः स्युः तर्हि वयं पुनरपि सङ्घटिताः सन्तः शक्तिं सम्पादयितुं शक्नुयाम इति उक्तवती। अनन्तरं सा नन्दनेन काशिना अन्यैः कैश्चित् सैनिकैः च सह ततः प्रस्थितवती। सर्वे शत्रुसैनिकाः जानन्ति स्म यत् जीवन्ती मृता वा राज्ञी गृहीता चेत् महान् पुरस्कारः प्राप्स्यते इति। वेगेन गच्छन्ती राज्ञी एकं चतुष्पथं प्राप्य कस्मिंश्चित् लघुमार्गे अग्रे गतवती। अनुसृत्य आगतैः सैनिकैः न ज्ञातं यत् राज्ञी अग्रे कुत्र गता इति। अतः ते चतुरः गणान् रचयित्वा अन्वेषणम् आरब्धवन्तः। राज्ञी किञ्चित् दूरं विना विघ्नम् अग्रे गतवती। एतावता सैनिकानां केनचित् गणेन तेषां गमनम् अभिज्ञातम्। अतः सः एतेषाम् अनुसरणम् अकरोत्। अग्रे एका नदी आगता। पूर्वतनः अश्वः एव यदि स्यात् तर्हि राज्ञी लीलया नदीम् अतिक्रम्य अग्रे अगमिष्यत्, किन्तु अयं नूतनः अश्वः न तादृशः प्रशिक्षितः। सः भीत्या स्थितवान्।
पुनः तीरम् अनुसृत्य अग्रे अगच्छत् च। एतावता शत्रुसैनिकाः राज्ञी समीपम् आगताः एव। उभयपक्षीयः सैनिकानां मध्ये युद्धम् आरब्धम्। राज्ञी नदीतीरम् अनुसृत्य गच्छन्ती तादृशम् एकं स्थलं प्राप्तवती यत्र नदीक्रमणं सुलभसाध्यम् आसीत्। किन्तु तावता तया नन्दनस्य चीत्कारः श्रुतः। सा वेगेन प्रतिगत्य खड्गेन आक्रमणकारिणं यमसदनं प्रेषितवती। व्रणितस्य नन्दनस्य साहाय्यार्थं प्रवृत्ता च। तावता कश्चन शत्रुसैनिकः राज्ञीं खड्गेन शिरसिं प्रहृतवान्। राज्ञी अधः पतिता। तावता अङ्गरक्षकाः तं द्रष्टुम् एकेन एव प्रहारेण गतप्राणं कृतवन्तः। रक्तसिक्ताः राज्ञी समीपस्थं कुटीरं प्रति नीतवन्तः च। राज्ञी मन्दस्वरेण उक्तवती, प्रियवीराः, प्राणनिर्गमनसमनन्तरम् एव मम अन्त्यसंस्कारः निर्वर्तनीयः। शत्रवः आगच्छन्तः सन्ति, ते मम शरीरं सर्वथा न स्पृशेयुः इति। अनन्तरक्षणे तस्याः शरीरं प्राणैः वियुक्तं जातम्। अश्रुतर्पणं दत्त्वा तस्याः अनुचराः काष्ठपर्णादीनि एकत्रीकृत्य तस्याः अन्तिमसंस्कारं निर्वर्तितवन्तः। एवं भारतीयेतिहासस्य प्रकाशमानम् एकं नक्षत्रम् अस्तम् अगच्छत्। इतिहासे एतादृशी वीरमहिला प्रायः अन्या न उपलभ्यते। जवाहरलालः तस्याः विषये वदति, जनानां मनस्सु चिरस्थायितया स्थितं नाम एकम् एव, झान्सी राज्ञी लक्ष्मीबाई इति। 20 वर्षीया एव सा देशार्थं कार्यं कुर्वती प्राणान् आहुतीकृतवती। शत्रुः आङ्ग्लसेनापतिः अपि तस्याः विषये उक्तवान् आसीत्, सर्वोत्तमा अप्रतिमा वीराङ्गना सा इति। एषा क्रान्तिः अल्पे एव काले परिक्षीणा जाता, यतः क्रान्तिनायकाः शौर्येण युद्धं कुर्वन्तः एकैकशः प्राणान् समर्पितवन्तः, आङ्ग्लैः शूलम् आरोपिताः वा। शौर्यं, साहसं, दूरदर्शिता, नेतृत्वम् इत्यादीनां गुणानाम् अभावः भारते कदापि न आसीत्। अभावस्तु आसीत् राजसु ऐक्यभावनायाः। अन्यराज्यम् अवरीकर्तुं निरन्तरं यत्नः प्रचलति स्म देशे। शत्रुराज्यं जेतुं विदेशीयशक्तेः अपि साहाय्यस्वीकरणे लज्जा न अनुभूता कैश्चित् राजभिः। क्रान्तेः परिसमाप्तेः अनन्तरम् आङ्ग्लसैनिकाः भारतीयानां विषये महत् दौर्जन्यम् आचरितवन्तः। लक्षशः निरपराधिनः जनाः तैः निर्दयं मारिताः। सहस्रशः ग्रामाः अग्निसात्कृताः। असङ्ख्यानां महिलानां शीलभङ्गः कृतः। अत्याचारः समाचरितः। दुर्गाणि लुण्ठितानि। तैः किं किं न कृतम्। मोगल राजं बहादुर शाह जाकरं, यश्च क्रान्तिकारिणं पक्षस्य समर्थकः आसीत्, बद्ध्वा रङ्गून् कारागारं प्रति प्रेषितवन्तः ते। वृद्धः सः कष्टानि सहमानः एव कारागारे प्राणान् अत्यजत्। अल्पः तृप्तिकरः अंशः नाम ब्रिटिश जनाः, नेतारः च ईस्ट इंडिया संस्थायाः जनैः कृतान् अत्याचारान्, दुष्टकृत्यानि, अमानवीर्यव्यवहारान् च सम्यक् खण्डितवन्तः। भारते प्रवृत्तस्य दुष्कृत्यस्य विचारणा प्रवृत्ता। राज्ञी विक्टोरिया राजक्षमां घोषितवती। ततः भारतीयराजानां तात्कालिकाधिकारः अनुमतः अभवत्। समाप्तम्।